ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। नमः संस्कृताय। शब्दः शृण्वन्ति? मम शब्दं शृण्वन्ति? हरि ओम्। आं महोदय। भवन्तः कथं सन्ति? सर्वे सुखिनः खलु? सर्वे सुखिनः सन्ति? आं महोदय। आं महोदय। आं महोदय। दुःखी कोऽपि अस्ति वा? कोऽपि नास्ति महोदय। कोऽपि नास्ति। सम्यक् साधु। एकवारं भवताम् उपस्थितिं स्वीकरोमि, तदनन्तरं गमिष्यामि। पूर्वस्मिन् वर्गे अंकिता भगिनी भवती आसीत्? आं महोदय। पूर्वस्मिन् वर्गे आसीत् भवती? आं महोदय। भवती आसीत्। सुपर्णा भगिनी भवती आसीत्? नासीत् खलु? सम्यक्। द्युति भगिनी नागतवती। जयश्री भगिनी भवती वर्गद्वयं न कृतवती खलु? कृतवती। सम्यक् साधु। भवत्याः किञ्चित् परिचयं कारयतु। अद्य भवत्याः प्रथमः वर्गः खलु? आं महोदय। अतः किञ्चित् परिचयं कारयतु। भवत्याः गृहं कुत्र? भवती इदानीं किं करोति? मम नाम जयश्री बावलिया। मम ग्रामस्य नाम धप्धपि। मम मण्डलस्य नाम दक्षिण 24 परगना। मम विश्वविद्यालयस्य नाम सिद्धो-कान्हू विश्वविद्यालय। इदानीं विद्यावारिधिं करोमि। इदानीं विद्यावारिधिं करोति। सिद्धो-कान्हूतः वा? आं महोदय। सिद्धो-कान्हू विश्वविद्यालयात् विद्यावारिधिं करोति। सिद्धो-कान्हू विश्वविद्यालयात् विद्यावारिधिं करोति। करोति न भवती तु अहं करोमि भवति। अहं वदामि यदा भवती करोति अहं करोमि। भवती वदति अहं खलु, तर्हि अहं सिद्धो-कान्हू विश्वविद्यालयात् विद्यावारिधिं करोमि। सिद्धो-कान्हू विश्वविद्यालयात् विद्यावारिधिं करोमि। सम्यक्। शोभनम्। तर्हि अद्य केवलं द्युति भगिनी नास्ति खलु? अन्ये सर्वे सन्ति। अस्तु महोदय, अहम् अस्मि। मम उपस्थिति भवतः अपि उपस्थितिं स्वीकृतवान् अहं। भवान् अस्ति। तर्हि भवन्तः सर्वे सुखिनः सन्ति खलु? महोदय, अहं देविका चटर्जी, अहमपि अस्मि। सर्वेषाम् अहम् उपस्थितिं स्वीकृतवान् अस्मि। केवलम् एका नास्ति, द्युति भगिनी नास्ति।
अन्ये सर्वे सन्ति। भवतां मध्यस्तरीय संस्कृत संभाषण वर्गे 8 छात्राः सन्ति। तेषु छात्रेषु एका छात्रा नास्ति। अन्ये सर्वे सन्ति। अस्तु, तर्हि पूर्वस्मिन् वर्गे मम अद्य तृतीयः वर्गः अस्ति खलु? तृतीयः वर्गः खलु? मम अद्य तृतीयः वर्गः। अहं प्रथमे वर्गे 4 सोपानानि उक्तवान्। स्मरन्ति खलु? कानि तानि सोपानानि? श्रवणं, पठनं, लेखनं, सम्भाषणम्। श्रवणं, पठनं, लेखनं, सम्भाषणम्। द्वितीये वर्गे भवत्सु केचन केवलं लेखनं कृतवन्तः, केचन पठनं कृतवन्तः, केचन श्रवणं कृतवन्तः। कृतवन्तः खलु? पूर्वस्मिन् वर्गे भवन्तः उक्तवन्तः अहं श्रुतवान्, संस्कृतं श्रुतवान्, अहं संस्कृतं पठितवान्, अहं संस्कृतेन सम्भाषणं कृतवान्, भवन्तः उक्तवन्तः। तर्हि अद्य वदतु, पूर्वस्मिन् सप्ताहे भवन्तः संस्कृतेन सम्भाषणं कर्तुं किं कृतवन्तः? श्रवणं वा, लेखनं वा, पठनं वा, सम्भाषणं वा, किं कृतवन्तः? श्रवणं कृतवती, पठनं कृतवती। श्रवणं कृतवती। किं श्रवणं कृतवती? यूट्यूब मध्ये गत्वा एक संवादमालां श्रुतवती। सम्भाषणशालां, संवादमालां श्रुतवती। आम्। सम्यक्, शोभनम्, उत्तमम्। अन्ये? अहं पठनं लेखनं च कृतवान्। भवान् पठनं लेखनं च कृतवान्। भवान् तु इदानीं स्नातकस्तरे अस्ति खलु? स्नातकं पठति खलु? आम्। तर्हि स्नातकस्तरे तु पठनं लेखनं भवत्येव। नाम भवतां पाठ्यपुस्तके ये विषयाः सन्ति तान् विषयान् व्यतिरिच्य, नाम तान् विषयान् त्यक्त्वा संस्कृतेन सम्भाषणं कर्तुं नाम प्रयत्नं कृतवान् वा? न महोदय। तर्हि कथं भवति? तदपि कर्तव्यं, किञ्चित् कर्तव्यं। प्रत्यहम् अर्धहोरा वा 1 होरा वा कर्तव्यं। प्रत्येक दिन 1 ঘন্টা অথবা আধ ঘন্টা ধরে তোমরা কিছুটা সংস্কৃতে সম্ভাষণ করার জন্য সংস্কৃতে কিছু অ্যাক্টিভিটি করো। সংস্কৃত শোনো বা পড়ো বা লেখো, যাই কিছু করো। সিলেবাসের বাদ দিয়ে সেটা একটু অতিরিক্ত থাকবে। अवगतवन्तः? अस्तु, शोभनम्। पूर्वस्मिन् वर्गे अहं किं पाठितवान्? पूर्वस्मिन् वर्गे अहं किं पाठितवान्? स्मरन्ति वा? आम् महोदय, अस्माकं दिनचरी सम्पर्के वयं वदामः। दिनचरी विषये चर्चा आसीत् अस्माकम्। दिनचरीम् आश्रित्य भवन्तः उक्तवन्तः। अस्तु, इतोपि? द्वितीया विभक्तिः। द्वितीया विभक्तिं
पाठितवान् तत्तु अन्तिमे पाठितवान् खलु आम् ततः पूर्वं स्थापयतु स्वीकरोतु इत्यादि शब्दस्योपि चर्चा कृतवती न किं किं स्वीकरोतु स्थापयतु स्थापयामि स्वीकरोमि इत्यादि शब्दः शोभनं साधु पुनः लकाराणाम् अभ्यासं कृतवन्तः खलु वयं आम् गच्छति गच्छतः गच्छन्ति गच्छसि गच्छतः गच्छथ गच्छामि गच्छावः गच्छामः वयं कृतवन्तः गच्छतु गच्छतां गच्छन्तु गच्छ गच्छतां गच्छत गच्छानि गच्छाव गच्छाम गच्छानि गच्छावः गच्छामः क्षम्यतां गच्छानि गच्छाव गच्छाम इत्येतेषां प्रयोगः कदा भवति यदा वयं यदा वयं किञ्चित् विषये अनुमति कस्मिंश्चित् विषये कस्मिंश्चित् विषये अनुमति ग्रहणं करोमि गृह्णामि तदा वयं यदा वयम् अनुमतिं गृह्णीमः तदा वयं लोट्लकारे उत्तमपुरुषस्य प्रयोगं कुर्मः यथा शेरामि की आस्बो महोदय आगच्छामि महोदय किमहम् आगच्छामि अहं गच्छामि अहं खादामि आमी की खाबो आमी की जाबो आमी की आस्बो एतादृशेषु प्रयोगेषु लोट् लकारे उत्तमपुरुषस्य प्रयोगः भवति अवगतवन्तः अनन्तरम् अहं द्वितीय विभक्तिं पाठितवान् कां विभक्तिं पाठितवान् द्वितीया विभक्तिं पाठितवान् द्वितीया विभक्तौ अहं केवलं पुंलिंग अकारान्त पुंलिंग शब्दस्य विषये पाठितवान् खलु स्मरन्ति वा शिक्षकः चषकं स्वीकरोति चषकं स्थापयति चषकं पश्यति खलु वयं पठितवन्तः अद्य भवन्तः पश्यन्ति दृश्यते वा महोदय अस्तु स्पष्टं दृश्यते क्लेशः न भवति खलु अस्तु तर्हि अद्य वयं नपुंसकलिङ्गशब्द अकारान्त नपुंसकलिङ्गशब्दानां पुनः आकारान्त स्त्रीलिङ्गशब्दानां ईकारान्त स्त्रीलिङ्गशब्दानां च द्वितीया विभक्ति विषये पठामः अस्तु ततः पूर्वं पुंलिङ्गे द्वितीया विभक्तौ वयं यत् यत् ज्ञातवन्तः तस्य किञ्चित् पुनः स्मारणं कुर्मः यथा बालकः बालकं बालकौ बालकान् आसीत् खलु
एकवचने द्वितीय विभक्तो बालक शब्दस्य किं भवति? बालकः, बालकौ, क्षम्यतां, बालकं, बालकौ, बालकान्। सिंहः किं भवति? सिंहं, सिंहौ, सिंहान्। श्रूयते? आम् महोदय। शब्दः श्रूयते? भवन्तः स्मरन्ति खलु? वानरः, वानरं, वानरौ। वदन्तु, सर्वे वदन्तु। वानरः, वानरं, वानरान्। सूर्यः, सूर्यान्। हरिणः, हरिणं, हरिणौ, हरिणान्। हरिणान्। हरिणः इति प्रथमविभक्तौ एकवचने, हरिणम् इति দ্বিতীয় বিভক্তौ একবচনে, হরিণः এটা হচ্ছে প্রথমা বিভক্তির একবচনে। ঠিক আছে, আমি শুধু শব্দের লিঙ্গটাকে বোঝানোর জন্য হরিণः, বালকः এটা বুঝিয়ে দিচ্ছি তোমাদেরকে, যে শব্দটা পুংলিঙ্গে আছে। ঠিক আছে, এবার তোমরা দ্বিতীয় বিভক্তি বলে বলে যাবে। অবগতवन्तः? स्क्रीन इति शब्दस्य संस्कृतं किं भवति? प्रदर्शिनी। स्क्रीन, प्रदर्शिनी। प्रदर्शिनी द्वारा दर्शयामि नाम प्रेजेंटेशन, प्रेजेंटेशन इति प्रदर्शिनी भवति। इदानीं मम स्क्रीन् नाम किं भवति, किं वक्तुं शक्यते, संगणकस्य संगणकचित्रं वा वाल्पेपर्। इदानीं न दृश्यते वा? स्क्रीन् न दृश्यते? दृश्यते, तस्य उपरि भाग अपरम् एकं चित्रं दृश्यते, द्वौ चित्रौ दृश्यते। न न, तत्तु तद् भवति, इदानीं तत् सम्यक् भविष्यति। इदानीं सम्यक् अस्ति खलु? आमाम्। इदानीं लैपटॉप मध्ये तथा भवति, ओहो, लैपटॉप मध्ये तथा भवन्ति न, तथा भवन्ति। यदा अहं करोमि तदानीं समस्या न भविष्यति। इदानीम् अनेकानि चित्राणि सन्ति। आम्, तथा भवति, चिन्ता नास्ति। यदा अहं प्रेजेंटेशन करिष्यामि तदानीं भविष्यति। इदानीं नाम लैपटॉप मध्ये प्रेजेंटेशन क्रियते चेत् एवं दर्श्यते, प्रदर्शनी क्रियते चेत् एवं दर्श्यते। अहम् एकत्र केवलं किं कृतवान्, शार्ट् कृतवान्, मिनिमैस् कृतवान् अस्ति, शार्ट् अस्ति, अतः मल्टिपल दृश्यते, द्विधा दृश्यते खलु? चिन्ता नास्ति, तत् सम्यक् भविष्यति। तर्हि अहं यद् वदामि, তাহলে আমি কেবলমাত্র এক বচন বলছি যাতে তোমরা লিঙ্গটা বুঝতে পারো। তোমরা সকলে দ্বিতীয় বিভক্তি বলবে। तर्हि वदन्तु, गजः, गजं, वदन्तु सर्वे, गजं, गजौ, गजान्। भल्लूकः, भल्लूकं, भल्लूकौ, भल्लूकान्। अश्वः, अश्वान्। मयूरः, मयूरं, मयूरौ, मयूरान्। मयू इति दीर्घ उकारः अस्ति। मयूरः, मयूरं, मयूरौ, मयूरान्। दण्डः, दण्डं, दण्डौ, दण्डान्। भिक्षुकः, भिक्षुकं, भिक्षुकौ, भिक्षुकान्। अध्यापकः, अध्यापकौ, अध्यापकान्। अध्यापकौ, अध्यापकान्। तर्हि भवन्तः अवगतवन्तः?
अस्तु। इदानीं तर्हि अकारान्त पुंलिङ्गशब्दविषये वयं किञ्चित् ज्ञातवन्तः खलु। तस्य द्वितीयाविभक्तौ रूपाणि कथं भवन्ति तद् विषये वयं ज्ञातवन्तः। इदानीं सम्यक् दृश्यते खलु। दृश्यते। आम् महोदय। आम्। वृद्धा अस्ति। का अस्ति? वृद्धा अस्ति। वृद्धा अस्ति। वृद्धा अस्ति। वृद्धा अस्ति। वृद्धा अस्ति। चायम् अस्ति। अत्र चायम् अस्ति। चायं दृश्यते। आम् दृश्यते। चायम् अस्ति। किमस्ति? चायम् अस्ति। चायम् अस्ति। वृद्धा अस्ति। चायम् अस्ति। वृद्धा चायं पिबति। वृद्धा किं पिबति? वृद्धा चायं पिबति। वृद्धा चायं पिबति। का चायं पिबति? वृद्धा चायं पिबति। वृद्धा चायं पिबति। वृद्धा किं पिबति? वृद्धा चायं चायं पिबति। वृद्धा किं करोति? वृद्धा चायं पिबति। चायं पिबति। तर्हि प्रश्नाः कथं कर्तव्याः इति भवन्तः अवगतवन्तः? आम् महोदय। सम्यक्। बालकः अस्ति। कः अस्ति? बालकः अस्ति। चित्रं दृश्यते खलु। आम् बालकः अस्ति। पुस्तकम् अस्ति। किमस्ति? पुस्तकम् अस्ति। बालकः पुस्तकं पठति। बालकः पुस्तकं पठति। बालकः किं पठति? बालकः पुस्तकं पठति। कः पुस्तकं पठति? बालकः किं पठति? बालकः पुस्तकं पठति। बालकः किं करोति? बालकः पुस्तकं पठति। बालकः पुस्तकं पठति। शिक्षकः अस्ति। कः अस्ति? शिक्षकः अस्ति। अहं शिक्षकः खलु। तर्हि शिक्षकः अस्ति। पत्रम् अस्ति। किमस्ति? पत्रम् अस्ति। कः अस्ति? पत्रम् अस्ति। कः अस्ति? शिक्षकः अस्ति। शिक्षकः अस्ति। किमस्ति? पत्रमस्ति। किमस्ति? पत्रमस्ति। शिक्षकः अस्ति। शिक्षकः अस्ति। शिक्षकः पत्रं पश्यति। शिक्षकः किं करोति? शिक्षकः पत्रं पश्यति। शिक्षकः पत्रं पश्यति। कः पत्रं पश्यति? शिक्षकः पत्रं पश्यति। शिक्षकः किं पश्यति? शिक्षकः पत्रं पश्यति। अवगच्छन्ति? आम्। सम्यक्। कः अस्ति? बालकः अस्ति। कः अस्ति? बालकः अस्ति।
पुष्पम् अस्ति किम् अस्ति पुष्पम् पुष्पम् अस्ति पुष्पम् अस्ति कः अस्ति पुष्पम् अस्ति बालकः बालकः अस्ति अस्ति किम् अस्ति पुष्पम् अस्ति पुष्पम् अस्ति पुष्पम् पुष्पम् अस्ति बालकः पुष्पं पश्यति बालकः पुष्पं पश्यति बालकः किं पश्यति बालकः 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 पुष्पं पश्यति बालकः पुष्पं पश्यति कः पुष्पं पश्यति बालकः बालकः पुष्पं पश्यति बालकः पुष्पं पश्यति वृद्धा अस्ति वृद्धा अस्ति वृद्धे स्तः के स्तः वृद्धे स्तः स्तः द्वे स्तः खलु दुजन আছে তো आम् तर्हि वृद्धा अस्ति वृद्धा अस्ति वृद्धे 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 स्तः के स्तः वृद्धे स्तः चायम् अस्ति चायम् अस्ति चायम् अस्ति चायम् अस्ति चाये स्तः के स्तः चाये स्तः चाये स्तः वृद्धे चाये वृद्धे चाये पिबतः अत्र प्रिंटिंग मिस्टेक् अस्ति प्रमादः अस्ति चाये भविष्यति चायम् अभवत् चाये भवति तर्हि वृद्धे चाये पिबतः वृद्धे के पिबतः वृद्धे पिबतः वृद्धे चाये पिबतः द्वे वृद्धे स्तः अतः पिबति न भवति किं भवति पिबतः किं भवति पिबतः पिबतः तर्हि वृद्धा अस्ति वृद्धा अस्ति वृद्धे स्तः के स्तः वृद्धे स्तः वृद्धे स्तः चायम् अस्ति चायम् अस्ति चाये स्तः के स्तः चाये स्तः चाये स्तः वृद्धा पिबति वृद्धा पिबति वृद्धे पिबतः वृद्धा पिबति वृद्धा पिबति वृद्धे पिबतः वृद्धे पिबतः वृद्धे पिबतः वृद्धे चायं पिबतः वृद्धे के पिबतः वृद्धे चायं पिबतः वृद्धे चायं पिबतः बालकः अस्ति बालकः अस्ति बालकौ स्तः कौ स्तः कौ बालकौ स्तः बालकौ स्तः बालकौ स्तः बालकः अस्ति बालकः अस्ति बालकौ स्तः बालकः पठति बालकः पठति बालकौ पठतः बालकौ पठतः बालकौ पठतः कौ पठतः बालकौ पठतः बालकौ पठतः बालकौ पठतः बालकौ किं कुरुतः बालकौ बालकौ पठतः बालकः पुस्तकं पठति
बालकः पुस्तकं पठति बालकौ पुस्तके पठतः बालकः पुस्तकं पठति बालकः पुस्तकं पठति बालकौ पुस्तके पठतः बालकौ के पठतः बालकौ पुस्तके बालकौ भवन्तः अवगच्छन्ति खलु भवन्तः अवगच्छन्ति उत आं महोदय उत काठिन्यम् अनुभवन्ति कठिन लक्ष्य न अनुभवामि सरलम् अनुभवामि सरलतया पाठयामि खलु बोधः भवति खलु आं महोदय शोभनम् तर्हि बालकः पठति बालकः पठति बालकौ पठतः बालकः पुस्तकं पठति बालकः पुस्तकं पठति बालकौ पुस्तकं पुस्तके बालकौ पुस्तके पठतः बालकौ के पठतः बालकौ पुस्तके पठतः कौ पुस्तके पठतः बालकौ पुस्तके पठतः बालकौ पुस्तके पठतः बालकौ के पठतः बालकौ पुस्तके पठतः बालकौ पुस्तके पठतः बालकौ किं कुरुतः बालकौ पुस्तके पठतः बालकौ पुस्तके पठतः अवगच्छन्ति अवगच्छन्ति सरलमस्ति आं महोदय शोभनम् पत्रमस्ति पत्रमस्ति पत्रे स्तः के स्तः पत्रे स्तः शिक्षकः अस्ति कः अस्ति शिक्षकः अस्ति शिक्षकः पश्यति शिक्षकः किं करोति शिक्षकः पश्यति शिक्षकः पश्यति शिक्षकः पत्रे पश्यति शिक्षकः के पश्यति शिक्षकः पत्रे पश्यति शिक्षकः पत्रे पश्यति सर्वे वदन्ति खलु शिक्षकः पत्रे पश्यति शिक्षकः पत्रे पश्यति कः पत्रे पश्यति शिक्षकः शिक्षकः पत्रे पश्यति बालकः अस्ति कः अस्ति बालकः अस्ति पुष्पम् अस्ति पुष्पम् अस्ति पुष्पे स्तः के स्तः पुष्पे स्तः पुष्पम् अस्ति पुष्पम् अस्ति पुष्पे स्तः के स्तः पुष्पे स्तः पुष्पे स्तः बालकः पुष्पे पश्यति बालकः के पश्यति बालकः पुष्पे पश्यति बालकः पुष्पे पश्यति कः पुष्पे पश्यति बालकः किं पश्यति बालकः पुष्पे पश्यति बालकः पुष्पे पश्यति बालकः पुष्पे पश्यति वृद्धा अस्ति वृद्धा अस्ति वृद्धा अस्ति
अस्ति वृद्धास्ति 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 वृद्धाः सन्ति काः सन्ति वृद्धाः सन्ति वृद्धास्ति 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 वृद्धाः सन्ति काः सन्ति वृद्धाः सन्ति वृद्धाः सन्ति चायमस्ति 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 चायानि सन्ति कानि सन्ति चायानि सन्ति काः सन्ति सर्वे किञ्चित् उच्चैः वदन्तु वृद्धाः सन्ति कानि सन्ति चायानि सन्ति चायानि सन्ति सर्वे सायं चायपानादिकं कृत्वा आगतवन्तः पठितुं भवन्तः सर्वे चायं पिबन्ति खलु अहमपि पिबामि तर्हि सर्वे चायं पीत्वा आगतवन्तः तर्हि काः सन्ति वृद्धाः सन्ति वृद्धाः सन्ति कानि सन्ति चायानि सन्ति चायानि सन्ति वृद्धा चायं पिबति वृद्धा चायं पिबति वृद्धा चायं पिबति वृद्धाः चायानि पिबन्ति वृद्धाः कानि पिबन्ति वृद्धाः चायानि पिबन्ति काः चायानि पिबन्ति वृद्धाः चायानि पिबन्ति वृद्धाः चायानि पिबन्ति वृद्धाः किं कुर्वन्ति वृद्धाः चायानि पिबन्ति वृद्धाः चायानि पिबन्ति पिबन्ति इत्यत्र सर्वे ध्यानं यच्छन्तु पिबन्ति इत्यत्र ब भवति ब किं भवति ब वर्गीयः वा भवति ब व न ब तर्हि वृद्धाः किं पिबन्ति क्षम्यतां वृद्धाः कानि पिबन्ति वृद्धाः चायानि पिबन्ति महिला अस्ति का अस्ति महिला अस्ति महिला अस्ति महिला पठति महिला किं करोति महिला पठति महिला पुस्तकमस्ति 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 पुस्तकानि सन्ति कानि सन्ति पुस्तकानि सन्ति महिला पुस्तकानि पठति महिला कानि पठति महिला पुस्तकानि पठति महिला कानि पठति पुस्तकानि पठति महिला पुस्तकानि पठति का पुस्तकानि पठति महिला पुस्तकानि पठति महिला पुस्तकानि पठति बालकः अस्ति कः अस्ति बालकः पश्यति बालकः किं करोति
बालकः पश्यति बालकः अस्मान् सर्वान् पश्यति वा तथा प्रतिभाति सः अस्मान् एव पश्यति আমাদেরকেই দেখছে মনে হচ্ছে তাই না परन्तु बालकः पुष्पाणि पश्यति बालकः कानि पश्यति बालकः पुष्पाणि पश्यति बालकः पुष्पाणि पश्यति बालकः पुष्पाणि पश्यति कः पुष्पाणि पश्यति बालकः पुष्पाणि पश्यति बालकः कानि पश्यति बालकः पुष्पाणि पश्यति तुहिनः भवान् वदति तुहिनः भवान् अस्ति नास्ति मन्यते सलेप् श्रुतवान् वा अन्ये सर्वे सन्ति भवन्तः एकवारं पश्यामि तुहिनः नास्ति अन्ये सर्वे सन्ति सर्वे वदन्ति खलु अवगच्छन्ति अहं किं पाठयामि आं महोदय महोदय रूपेण अवगच्छामि सैड् भवति चेत् सम्यगेव भवति तर्हि किम् अभवत् पुष्पं पुष्पे पुष्पाणि चायं द्वितीया विभक्तौ चायं चायानि पुस्तकं पुस्तके पुस्तकानि धनं धनानि पत्रे पत्राणि क्षुरपत्रं क्षुरपत्रं क्षुरपत्राणि क्षुरपत्रं नाम किम्? पत्रं शब्दस्य अर्थ किम् शब्दस्य अर्थः भवति ब्लेड् ब्लेड् अच्छा अस्तु ब्लेड् जलं जले जलानि जलं जले जलानि फलं फलं फले फले फलानि फलं फले फलानि विमानं विमानानि लोकयानं लोकयानानि व्यजनं व्यजनानि उपनेत्रं उपनेत्राणि सोपानं सोपानानि उद्यानं उद्यानानि सस्यं सस्यं सस्यानि अश्वं न भवति अश्वं अश्वं किं भवति अश्वं अश्वौ अश्वान् बालकं बालकान् बालकः बालकं बालकौ बालकान् एखाने पुष्पम এটা क्लिबलिंग शब्द अत्र क्लिबलिंग शब्दः अस्ति पुष्पम अस्य द्वितीया विभक्तौ पुष्पम पुष्पे पुष्पाणि अवगतवन्तः महोदय अस्तु तर्हि कुत्रापि क्लेशः अस्ति अस्ति
अस्ति। अस्तु, इदानीम् अहं शब्दं वदामि। भवन्तः अहं संख्यामपि वदिष्यामि। भवन्तः विभक्तिं योजयित्वा वाक्यं वक्तुम् अर्हन्ति। आं महोदय। आं महोदय। बालकः मन्दिरं (2) गच्छति। किं भविष्यति? मन्दिरे गच्छति। सर्वे वदन्तु। बालकः मन्दिरे गच्छति। बालकः मन्दिरे गच्छति। मन्दिरं मन्दिरे न, बालकः मन्दिरे गच्छति खलु? मन्दिरं बालकः मन्दिरं गच्छति। बालकः मन्दिरं मन्दिरम् इति 2 अस्ति। 2 नाम दुटी मन्दिर। ठीक আছে? तर्हि अच्छा अच्छा। बालकः मन्दिरे गच्छति खलु? युवकः सोपानं ब्रैकेट् मध्ये 12 आरोहति। किं भविष्यति? बालकः सोपानानि आरोहति खलु? अवगतवन्तः? सिंहः हरिणः 2 पश्यति। किं भवति? हरिणौ पश्यति। सिंहः हरिणौ पश्यति। सम्यक् अवगतवन्तः? आं महोदय। तर्हि भवन्तः नपुंसकलिङ्गयोगे द्वितीयविभक्तौ पञ्चवाक्यानि वक्तुं शक्नुवन्ति? आं महोदय। आं महोदय। एकैकः वदतु। प्रथमं कः वदिष्यति? हरि ओम्। अहं ह्यः मित्राय पुष्पं दत्तवती। मित्राय पुष्पं दत्तवती भवति। अस्तु, एकं वाक्यम् अपरम्। अत्र शब्दाः सन्ति। एतान् शब्दान् दृष्ट्वा अपि भवन्तः वक्तुं शक्नुवन्ति। ग्रन्थालये बहवः पुस्तकानि सन्ति। बहवः न भवति, बहूनि पुस्तकानि सन्ति। बहूनि पुस्तकानि सन्ति। अस्तु, वृक्षे बहूनि पत्राणि सन्ति। बहूनि पत्राणि वृक्षात् भूमौ एव पतन्ति। तदानीं तत्र द्वितीया विभक्ति न भवति। द्वितीया विभक्तौ अहं वदामि। बहूनि पत्राणि वृक्षात् भूमौ एव पतन्ति। अत्र न इतः पूर्वं भवती उक्तवती खलु, क्षम्यताम्, ग्रन्थालये बहूनि पुस्तकानि सन्ति इति खलु? आं महोदय। तदानीमपि पुस्तकानि इत्यत्र प्रथमा विभक्ति भवति, द्वितीया विभक्ति न भवति। अहं ग्रन्थालये पुस्तकानि पठितवती इति वदतु, तदानीं द्वितीया विभक्ति भवति।
पुस्तकानि महोदय जैसे पुस्तकानि फलं फले फलानि प्रथम विभक्ति प्रथमा विभक्ति द्वितीया विभक्तौ अपि फलं फले फलानि भवति खलु। आं महोदय तदानीं यदा अहम् अस्मि नाम अस्ति स्तः सन्ति भवति खलु। ग्रन्थालये पुस्तकानि सन्ति, अत्र पुस्तकानि इत्यत्र प्रथमा विभक्तिरस्ति। का विभक्तिरस्ति? प्रथमा विभक्ति। अतः अहं तु प्रथमा विभक्तिं न पाठयामि, अहं द्वितीयां विभक्तिं पाठयामि खलु। श्रूयते खलु? आं महोदय सम्यक्, शोभनम्। वदतु। अहं अहं ग्रन्थालये पुस्तकानि पठितवती, अथवा वदतु त्वम्। यः अहं मम पिता धनं लब्धवान्। दुता किं किं यः मम पिता धनं लब्धवान्। मम पिता धनं लब्धवान्। अस्तु। जलं पिबतु तूष्णीमेव तिष्ठतु। तूष्णीं तिष्ठतु। अस्तु। जलं पिबतु तूष्णीं तिष्ठतु। तूष्णीम् इति अव्ययम् अस्ति। आं महोदय। अस्तु। अन्ये कोऽपि वक्तुम् इच्छति? वदतु। अहं पुष्पे पश्यामि। आवां चाये पिबतः। पिबतः भवति, आवाम् अस्ति। पिबामः। पिबावः। आवां चाये पिबावः। अहं शूरपत्राणि क्रीणोमि। अहं शूरपत्राणि क्रीणोमि। अहं तस्मै धनं ददामि। अहं तस्मै धनं ददामि। अस्तु। अन्या कापि वक्तुम् इच्छति? प्रिया भगिनी वदतु भवती। बालकाः पुस्तकानि पठन्ति। बालकाः पुस्तकानि पठन्ति। शोभनम्। अहं चायं पिबामि। शिक्षकः पुष्पे पश्यति। शिक्षकः पुष्पे पश्यति। शिक्षकः पुष्पकानि शिक्षकौ पुष्पे पश्यतः। शिक्षकौ पुष्पे पश्यतः। शोभनम्। बालकानि बालकौ बालकौ पुष्पाणि पश्यतः। बालकौ पुष्पाणि पश्यतः। अस्तु। शोभनम्। अन्या कापि? अहं पुष्पं चिनोमि।
भवती वदतु, न श्रूयते। प्रातः अहं पुष्पं चिनामि। चिनोमि। मम भ्रा चिनामि न चिनोमि। प्रातः अहं पुष्पं चिनोमि। हम्म, मम भ्राता पुस्तकं पठति। हम्म, पात्रे स्वल्पं जलम् अस्ति। हम्म। स्वल्पं जलम्, अत्र मम जलं पिता भवति न भवति। स्वल्पं जलम् अस्ति। अस्ति इत्यत्र योगे जलम् इत्यत्र द्वितीया विभक्ति नास्ति, प्रथमा विभक्तिरस्ति। द्वितीया विभक्तिं वदतु। मम पिता प्रतिदिनं चायं पिबति। किं वदतु? मम पिता हम्म, प्रतिदिनं पिबति। प्रतिदिनं किं पिबति? किं पिबति? चायं पिबति। चायं पिबति। अस्तु अस्तु। इतोपि वृक्षात् पत्रं প্রথমাই হয়ে যাচ্ছে। तत्र प्रथमा भवति। प्रथमाई हो जाচ্ছে। अस्य संस्कृते प्रयोगः किं भवति? संस्कृते प्रयोगः कथं भवति? प्रथमा एव भवति। प्रथमाई हो जाচ্ছে, नाम प्रथमा एव भवति। আরে মাঝে কেউ একজন বলল আরে আর বলেছে, শ্রেয়াদি মনে বলছিলে আরে আর কি বলবো, আর अस्य संस्कृतं भवति इतोपि। इतोपि इतोपि। अस्तु। भक्तः अस्ति। कः अस्ति? भक्तः अस्ति। भक्तः माला अस्ति। का अस्ति? माला अस्ति। भक्तः मालां धरति। भक्तः मालां धरति। भक्तः कां धरति? भक्तः मालां धरति। भक्तः मालां धरति। कः मालां धरति? भक्तः मालां धरति। भक्तः मालां धरति। भक्तः कां धरति? भक्तः मालां धरति। भक्तः मालां धरति। अध्यापकः अस्ति। कः अस्ति? अध्यापकः अस्ति। अध्यापकः अस्ति। कः अस्ति? कः अस्ति? शिक्षकः अस्ति। पुस्तिका अस्ति। का अस्ति? पुस्तिका अस्ति। शिक्षकः पुस्तिकां पश्यति। शिक्षकः कां पश्यति? शिक्षकः पुस्तिकां पश्यति। शिक्षकः पुस्तिकां पश्यति।
पत्रिका अस्ति का अस्ति पत्रिका अस्ति पत्रिका अस्ति युवकः अस्ति कः अस्ति युवकः अस्ति युवकः अस्ति युवकः अस्ति पत्रिका अस्ति युवकः अस्ति युवकः पत्रिकां पठति युवकः पत्रिकां पठति युवकः कां पठति युवकः पत्रिकां पठति युवकः पत्रिकां पठति युवकः पत्रिकां पठति कः पत्रिकां पठति युवकः पत्रिकां युवकः पठति पत्रिकां पठति युवकः किं पठति युवकः पत्रिकां पठति युवकः पत्रिकां पठति भक्तः अस्ति कः अस्ति भक्तः अस्ति माला अस्ति माला अस्ति माले स्तः के स्तः माले स्तः माले स्तः भक्तः अत्र अपि टैपिङ्ग् मिस्टेक् अस्ति माले धरति भविष्यति भक्तः माले धरति भक्तः के धरति भक्तः माले धरति माले धरति भक्तः माले धरति भक्तः के धरति भक्तः माले धरति कः माले धरति भक्तः माले धरति भक्तः माले धरति पुस्तिका अस्ति पुस्तिका अस्ति पुस्तिके स्तः के स्तः पुस्तिके स्तः पुस्तिके स्तः शिक्षकः पुस्तिके पश्यति शिक्षकः के पश्यति शिक्षकः पुस्तके पश्यति शिक्षकः पुस्तिके पश्यति कः पुस्तिके पश्यति शिक्षकः पुस्तके पश्यति शिक्षकः पुस्तिके पश्यति वृद्धः अस्ति वृद्धः अस्ति वृद्धौ स्तः कौ स्तः वृद्धौ स्तः वृद्धौ स्तः वृद्धः पत्रिकां पठति वृद्धः पत्रिकां पठति वृद्धौ पत्रिके पठतः वृद्धौ के पठतः वृद्धौ पत्रिके पठतः वृद्धौ पत्रिके पठतः कौ पत्रिके पठतः वृद्धौ पत्रिके पठतः वृद्धौ किं कुरुतः वृद्धौ पत्रिके पठतः वृद्धौ पत्रिके पठतः भक्तः अस्ति कः अस्ति भक्तः अस्ति मालाः सन्ति काः सन्ति मालाः सन्ति भक्तः मालाः धरति भक्तः मालाः धरति भक्तः काः धरति भक्तः मालाः धरति भक्तः मालाः धरति भक्तः मालाः धरति कः मालाः धरति
भक्तः मालाः धरति भक्तः मालाः धरति। पुस्तिकास्ति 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 पुस्तिकाः सन्ति। काः सन्ति? पुस्तिकाः सन्ति पुस्तिकाः सन्ति। शिक्षकः पुस्तिकाः पश्यति। शिक्षकः काः पश्यति? शिक्षकः पुस्तिकाः पश्यति शिक्षकः पुस्तिकाः पश्यति। शिक्षकः किं करोति? शिक्षकः पुस्तिकाः पश्यति शिक्षकः पुस्तिकाः पश्यति। पत्रि नरः अस्ति नरः अस्ति नरः अस्ति नरः अस्ति नराः सन्ति। के सन्ति? नराः सन्ति के सन्ति? नराः सन्ति पत्रिकास्ति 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 पत्रिकाः सन्ति। काः सन्ति? पत्रिकाः सन्ति अत्र भवन्तः किञ्चित् नाम भेदम् अवगच्छन्तु। नरः अस्ति नरः अस्ति नरः अस्ति नराः सन्ति। के प्रश्नः किं भवति? के सन्ति? तर्हि नरः सन्ति पुल्लिङ्गे यदा प्रश्नः तदा के। नरः इति पुल्लिङ्गे अस्ति, तदा यदा प्रश्नः तदा पुल्लिङ्गे के सन्ति। नराः सन्ति। पत्रिकास्ति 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 पत्रिकाः सन्ति। प्रश्नः काः सन्ति? पत्रिकाः सन्ति पत्रिकाः सन्ति। नराः पत्रिकाः पठन्ति। नराः पत्रिकाः पठन्ति। नराः काः पठन्ति? नराः पत्रिकाः पठन्ति नराः पत्रिकाः पठन्ति। नराः किं कुर्वन्ति? नरः पत्रिकाः पठन्ति नराः पत्रिकाः पठन्ति नराः पत्रिकाः पठन्ति। तर्हि अवगतवन्तः भवन्तः? आम् महोदय। आं महोदय तर्हि वदन्तु। माला मालां माले मालाः। पुस्तिका मालां पुस्तिके पुस्तिके पुस्तिकाः पत्रिका पुस्तिकां पत्रिके पत्रिकाः बालिकां बालिकाः बालिकाः गोशाले गोशालाः पिपीलिकां पाठशाले पाठशालाः। वदन्तु सर्वे। वृद्धा वृद्धां वृद्धे वृद्धाः वृद्धां वृद्धे वृद्धाः। कोलिका कोलिका कोलिके कोलिकाः कोलिका नाम जानाति? जानाति? कोलिका नाम किं? कुड़ी कुड़ी फुलेर कुड़ी। पेटिका पेटिकां पेटिका नाम किं?
বাক্স पेटिका ट्रंक बाक्सो बाक्सो देवता देवता देवताम देवते देवताः देवतां देवते देवताः अध्यापिका हाँ? किं महोदय पाचिका शाटिकां अध्यापिका अध्यापिकाम् अध्यापिके अध्यापिका किं महोदय नास्ति अवगतवन्तः आं महोदय हम्म। गोशाला 2 गोशाला गोशाला गोशालां गोशाले गोशालां गोशालाः इदानीम् अहं सन्दर्भं ददामि भवन्तः वदन्तु अहं लिखित्वा द्रक्ष्यामि पश्यन्ति मम किं महोदय स्क्रीन् पश्यति आं महोदय वाक्यं वदतु किं भवति वदन्तु वदन्तु अध्यापिका अध्यापिका छात्रे पाठयति बालकाः छात्रे पाठयति पत्रिकाः पठति पत्रिकाः पठति किं किं पुनः वदतु अध्यापिका अध्यापिका छात्रे छात्रे पाठयति पाठयति बालकाः पत्रिकाः पठति छात्र अध्यापिकाः पृच्छति पृच्छति छात्रा अध्यापिका किं भवति छात्राः छात्रे अध्यापिकाः अत्र अध्यापिकाः अध्यापिका छात्रे पाठयति छात्रे अध्यापिकाः पृच्छति छात्रा अध्यापिका पृच्छति न श्रूयते महोदय न श्रूयते स्पष्टरूपेण न श्रूयते न श्रूयते न श्रूयते मम अधुना श्रूयते श्रूयते
नेटवर्क तो सम्यक् अस्ति न जानाति। श्रूयते खलु? भक्तः माला स्वीकरोति करोति महोदय भक्तः माला स्वीकरोति किं भवति? भक्तः हरि ओम् अस्ति वा? स्पष्टरूपेण न श्रूयते। नेटवर्क तो श्रूयते। भक्तः मालाः स्वीकरोति। हरि ओम् न श्रूयते? श्रूयते श्रूयते। भक्तः मालाः स्वीकरोति। भक्तः मालाः स्वीकरोति। अनुजः कलिका स्क्रीन् न दृश्यते मे। एवं भवति। इदानीं दृश्यते? न दृश्यते। दृश्यते दृश्यते दृश्यते? दृश्यते। दृश्य अनुजः कलिका चिनोति किं भवति? अनुजः अनुजः कलिके चिनोति। अनुजः कलिके चिनोति। तर्हि भवन्तः अवगतवन्तः? आं महोदय। आं महोदय। एकैकम् उदाहरणं वक्तुं शक्नुवन्ति? आं महोदय। वदतु एकम् उदाहरणम्। मम पिता वृक्षैः सह लताः पश्यति। मम पिता वृक्षैः सह सह लताः लताः पश्यति। पश्यति न शोभनम्। न न मम पिता रामेण सह लताः पश्यति। रामेण सह लताः पश्यति। लताः पश्यति। अस्तु। अन्य कोऽपि? किं वदितुं वदति महोदय? एवं स्त्रीलिङ्गे द्वितीयाविभक्तौ एकम् उदाहरणम्। द्वितीया विभक्ति? अकारान्त स्त्रीलिङ्गे द्वितीया विभक्ति। यदहं पाठितवान् तस्यैव एकम् उदाहरणम्। अहं दूरवाणीं पश्यामि। अन्य कोऽपि? दूरवाणी तु न पाठितवान् खलु इदानीं आकारान्त स्त्रीलिङ्गम्।
आकारांत से। हाँ हाँ माता। अहम उत्पीठिकाम वसामि उपविशामि। तर्हि उत्पीठिकायां वसामि भवति, उत्पीठिकां वसामि न भवति। अस्तु उत्पीठिकायाम् अहम् उत्पीठिकां स्थापयामि। आम् आम् अहम् उत्पीठिकां स्थापयामि। सीता माले धारयति। अहं कलिकानि चिनोमि। कलिकानि न भवति, न कलिकाः। अहं कलिकाः चिनोमि। शिक्षकः बालकेभ्यो पुस्तकानि ददाति। शिक्षकः बालकेभ्यः पुस्तकानि ददातु शकलिङ्गे आकारान्ते पुस्तक ददातु। पुस्तिका पुस्तिका नाम एक्सरसाइज। तर्हि अवगतवन्तः? हरि ओम्। अस्तु, पश्यति स्क्रीन् पश्यति भवन्तः? आं महोदय। आं महोदय। शोभनम्। आं महोदय। सरस्वती अस्ति। का अस्ति? सरस्वती सरस्वती अस्ति। सरस्वती अध्यापकः सरस्वतीं नमति। अध्यापकः न श्रूयते। सरस्वतीं नमति। नमति। अध्यापकः कां नमति? अध्यापकः सरस्वतीं नमति। अध्यापकः सरस्वतीं नमति। देवी का अस्ति? का अस्ति? न श्रूयते। न श्रूयते। देवी अस्ति। का अस्ति? देवी अस्ति। बी अस्ति। देवी अस्ति। अमितः देवी पूजयति। अमितः कां पूजयति? अमितः पूजयति। न श्रूयते? স্যার বিকট একটা শব্দ আসছে। मम तु नास्ति। इदं पुनः एकवारं वदतु। देवी अस्ति। का अस्ति? देवी अस्ति। अमितः अस्ति। कः अस्ति? अमितः अस्ति। अमितः देवीं पूजयति। अमितः पूजयति। अमितः देवीं पूजयति। कः देवीं पूजयति? अमितः देवीं पूजयति। अमितः किं करोति? अमितः किं करोति? अमितः देवीं पूजयति। अमितः देवीं पूजयति। सरस्वती अस्ति। सरस्वती अस्ति। सरस्वत्योस्तः। के स्तः? सरस्वत्योस्तः।
सरस्वत्यौ स्तः। सरस्वती अस्ति, सरस्वती अस्ति, सरस्वत्यौ स्तः। अध्यापकः अध्यापकः सरस्वत्यौ नमति। अध्यापकः के नमति? अध्यापकः सरस्वत्यौ नमति। अध्यापकः सरस्वत्यौ नमति। कः सरस्वत्यौ नमति? अध्यापकः सरस्वत्यौ नमति। अध्यापकः सरस्वत्यौ नमति। देवी अस्ति, देवी अस्ति, देव्यौ स्तः। देवी देवी अस्ति, देव्यौ स्तः। अमितः देव्यौ पूजयति। अमितः के पूजयति? अमितः देव्यौ पूजयति। अमितः देव्यौ पूजयति। कः देव्यौ पूजयति? अमितः देवौ पूजयति। देवं देव्यौ। देवी अस्ति, देव्यौ। अमितः देव्यौ पूजयति। सरस्वती अस्ति, सरस्वती अस्ति, सरस्वती अस्ति, सरस्वत्याः सन्ति। काः सन्ति? सरस्वत्यः सरस्वत्यः सन्ति। सरस्वत्यः सन्ति। सरस्वत्याः सन्ति। सरस्वत्याः सन्ति। काः सन्ति? सरस्वत्यः सन्ति। अध्यापकः सरस्वतीः नमति। अध्यापकः सरस्वतीः नमति। अध्यापकः काः नमति? अध्यापकः नमति। अध्यापकः सरस्वती नमति। देवी अस्ति, देवी अस्ति, देवी अस्ति, देव्यः सन्ति। काः सन्ति? देव्यः सन्ति। देव्याः सन्ति। देवी अस्ति, देवी अस्ति, देवी अस्ति, देव्याः सन्ति। अमितः देवीः पूजयति। अमितः काः पूजयति? अमितः देवी पूजयति। देवी देवीः पूजयति। अमितः काः पूजयति? अमितः देवीः पूजयति। अमितः देवीः पूजयति। तर्हि किं जातं? सरस्वतीं सरस्वत्यौ सरस्वतीः। सर्वे वदन्तु देवीं देवीं देव्यौ देव्यौ देवीः। जननी जननीं जनन्यौ जननीः। पार्वतीं पार्वतीः अंकनी अंकन्यौ अंकनीः। चालनीं चालनीं चालन्यौ चालिनीः।
लेख लेखनी लेखन्यौ लेखनीः कर्तरी कर्तरीं कर्तर्यौ कर्तरीः कर्तरीं कर्तर्यौ कर्तनीः श्वेता महोदय हरि ओम भगिनी भगिनी भगिन्यौ भगिनीं भगिन्यौ भगिनीः भगिन्यौ भगिनी वदन्तः अधुना अहं किञ्चित् वदामि। वदतु भवती। हरि ओम महोदय अनुजः जननी आह्वयति किं भवति? अनुजः जननीम् आह्वयति। किं भवति? अनुजः जननीम् आह्वयति। तदनन्तरं छात्राः घटी पश्यन्ति। छात्राः घटी पश्यन्ति। पुनः वदतु। छात्राः घटी पश्यन्ति। पश्यति। पश्यन्ति छात्राः छात्राः घटीः पश्यन्ति। किं भवति? सरस्वती पार्वती नमति किं भवति? सरस्वती पार्वती नमति। सरस्वती पार्वती इत्यत्र किं भवति? सरस्वती पार्वती नमति। सरस्वती पार्वतीः नमति। सरस्वती पार्वतीः पार्वती नमति। तो একজন। পার্বতী মানে দুর্গাপুজো দেখতে গেছে, অনেকগুলো ঠাকুর আছে, ও আচ্ছা। তাহলে কি হবে? পার্বতী সরস্বতী নমতি। সরস্বতী এখানে কোনো একজন মেয়ে ভাবো, মহিলা, তা পার্বতী নমতি। অবগতবতী? सम्यक् रोचते। तर्हि भवन्तः इदानीं मिश्रणाभ्यासः भविष्यति। तर्हि अश्वः अश्वम् अश्वौ अश्वौ अश्वाः अश्वान् अश्वान् अश्वः अश्वौ अश्वान् जनकः जनकं जनकौ जनकान्
लेखनी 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 लेखनो लेखनीः लेखनी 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 लेखन्यो लेखन्यौ लेखनीः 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 माला मालां माले मालाः माला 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 ले माला कलिका कलिका कलिकां कलिकाः घटी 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 घटीं घटी घट्यौ घटीः घटीः घटीं घट्यौ घट्टिः घटीं घट्यौ घटीः चन्द्रः चन्द्रं चन्द्रौ चन्द्रान् चन्द्रान् चन्द्रं चन्द्रौ चन्द्रान् दर्पणं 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 दर्पणे दर्पणं दर्पणे दर्पणानि द्विचक्रिका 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 द्विचक्रिके चक्रिकां द्विचक्रिके द्विचक्रिकाः द्विचक्रिकाः वेल्लनी वेल्लनी बेलन्यौ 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 बेलनीः वेल्लनीः तर्हि अत्र कुत्रापि संशयः अस्ति वा नास्ति संशयः संशयः नास्ति भवन्तः सर्वे सम्यक् ज्ञातवन्तः आं महोदय भवतां प्राथमिकस्तरे विशेषक्रियापदानां परिचयः आसीत् विशेषक्रियापदानाम् जानाति इत्युक्ते महोदय जानाति करोति गृह्णाति चिनोति शक्नोति आं महोदय एतेषां आं महोदय जानाति वक्तुं शक्नुवन्ति जानाति आं महोदय तर्हि वदन्तु सर्वे जानाति जानीतः जानन्ति जानाति सर्वे वदन्तु जानाति जानन्ति खलु सर्वे महोदय अथवा अभवत् जानाति जानीतः जानन्ति पूर्वस्मिन् कक्षायाम् एतेषां परिचयः नाभवत् खलु आं महोदय अस्तु, परन्तु तर्हि एतेषां वक्तुं परिचयं शक्नोमि वयं तर्हि वदन्तु के के वक्तुं अहम् शक्नुवन्ति वक्तुं शक्नुवन्ति आं महोदय तर्हि वदतु शृणोमि अहम् एकवारम् अहं महोदयं जानामि न केवलं रूपाणि विस्मितवती जानाति जानीतः जानन्ति जानासि जानीथः जानीथ जानामि जानीवः
जानीमः। अस्मिन् विषये वयं परस्मिन् वर्गे जानीमः। वदन्तु पाठे कुत्रापि क्लेशः अनुभूयते वा अथवा अवगम्यते अहं यद् वदामि? क्लेशं न अनुभूयते। क्लेशः न अनुभूयते। सम्यक् अवगच्छामि। अहं यद् वदामि भवन्तः अवगच्छन्ति? अहं यद् वदामि आं महोदय। सम्यक् शोभनम्। भवत्सु संस्कृतभारत्याः वर्गं के कृतवन्तः? संस्कृतभारत्याः वर्गं कृतवती भवती? आं महोदय। कुत्र कृतवती? आन्लैन् माध्यमेन कृतवती। ऑनलाइन माध्यमेन? आं महोदय। कुत्र भवति स्म? दक्षिण बङ्गप्रान्ततः आन्लैन् माध्यमेन अभवत्। कः पाठयति स्म? महोदयानां नाम जानाति? आं महोदय। विश्वजित् महोदय। विश्वजित् प्रामाणिक महोदय। आमाम्। अन्य महोदय बहु सम्यक् पाठयति। आं महोदय। उत्तमं पाठयति महोदय। अन्यः कोऽपि? तर्हि अस्माकं पाठे भवतां कुत्रापि सन्देहः नास्ति खलु? तर्हि अहम् इदानीं किञ्चित् वाक्यं वदामि, भवन्तः ट्रान्स्लेशन् कर्तुं शक्नुवन्ति? बङ्गभाषया वदामि। প্রচেষ্টা করেন। अस्तु, আমরা দুজনে জল পান করছি। आवां जलं আবাম জলম পিবাবাহ। पिबतः আবাম জলম पिबावः জলম পিবাবহ। আমরা স্কুল যাচ্ছি। আমরা যাচ্ছি। আমরা স্কুলে যাচ্ছি। विद्यालयं गच्छामः। वयं विद्यालयं वयं गच्छामः। विद्यालयं वयं विद्यालयं गच्छामः। শিক্ষক মহাশয়েরা বকছেন। शिक्षकाः শিক্ষকাः তাড়ায়ন্তি। শিক্ষকাः তাড়ায়ন্তি। তাড়ায়ন্তি। তাড়ায়ন্তি মানে হচ্ছে কি পেটানো, আর বকা এই অর্থে तर्जयन्ति। তাড়ায়ন্তি। হ্যাঁ। तर्जयन्ति। शिक्षकाः तर्जयन्ति। সাইকেল কিনছে। কি মহোদয়?
রাম দুটি সাইকেল কিনছে। রাম रामः কিনছে। के द्विचक्रिके क्रीणोति क्रीणाति। রামः দ্বিচক্রিকে। তুমি পেনগুলি রাখো। न श्रूयते महोदय। पेनগুলি राखो। তুমি पेनগুলি রাখो। न श्रूयते शब्दस्य कर्तनं भवति। हरि ओम। इदानीं श्रूयते। তুমি পেনগুলি রাখো। त्वं त्वां लेखनीं स्थापयतु। त्वं त्वं लेखनीं स्थापयतु। स्थापयतु। कहाँ वदतु। त्वां लेखनीं स्थापयतु। তুমি পেনগুলি রাখো। বারটা ভালো पेनगुलि लेखनीः स्थापयतु। लेखन्याः कर्ता कः। त्वं लेखनीः कोई औसी लेखनी। त्वं त्वां लेखनीः स्थापयतु। हाँ श्रूयते महोदय।